ವಿಡಿಯೋ ಜಾಯ್ ಮಾಡಿ ಭಾಷಾ ಸಂಸ್ಕೃತ ಭಾಷಾ ಸಂಸ್ಕೃತ ಭಾಷಾ ಸರ್ವೇ ಅತ್ರ ಸಂಸ್ಕೃತೇನೈವ ಸಂಭಾಷಣಂ ಕುರ್ವಂತಿ. एतदपि स्थापयतु. कति रूप्यकाणि? वयं रेशिङ्ग् बाग् मध्ये स्मः. आं, केशवगुलिराम हेडगेवार् महोदयस्य स्मारकम् अस्ति. इदानीं गत्वा तत्र स्वीकृत्य अस्माकं मित्रं धनञ्जयः तस्य रङ्गवल्ली चित्रं पश्यन्तु, अत्र स्थापयामि. वाव्! एषः श्रीपतिः, अस्माकं चलच्चित्रस्य नटः, अभिनेता. किमपि नास्मि, एवं शयनं करोमि. खाद्यानि बहु उत्तमानि. किं किं खादितवान्? अस्तु, पर्याप्तम्. एडिटिङ्ग् कर्तुं बहु कष्टं भवति. इतः इतः किञ्चित् पृष्ठे गच्छतु. जातं सर्वे न दृश्यन्ते. हा, एवम् एवं, बहु सम्यक्. श्रीकृष्णजितमन्यो, हरियो हरियो, मिलामः. कुतः? अहं भवतः उत्कलतः. एते स्वागतकाराः सन्ति. सभाभवनमस्ति. ए, अत्र एकं चित्रं स्वीकुर्मः भो. मार्गः एतदेव स्थापयति. सुरेश भट्टसभागृहं अत्र अद्य उद्घाटनसत्रं, किञ्च चलच्चित्रस्य उद्घाटनमपि भवति. वदतु. जयतु संस्कृतम्. समागताः अत्र एवमस्ति. भवन्तः वार्तालापं कुर्मः. सर्वे अस्मान् दृष्ट्वा हसन्तः सन्ति. वयं चिन्ता एव न कृतवन्तः. तत्र सर्वे संस्कृतछात्राः. अहं बालकेन्द्रस्य छात्रः अस्मि. मम माता बालकेन्द्रस्य शिक्षिका अस्ति. एतादृश कार्यक्रमः जातः. इन्फार्मेशन् केवलं पिक्निक् कृते गतवन्तः. तत् फोटोवत् दृश्यते, तथा मास्तु. विचारं स्थापयामि. मञ्जुनाथ पृथुकं खादति. एतेषां कृते अपि ददातु, स्वीकरोतु.
काकः इदानीं घटे विद्यमानं जलं कथं पिबति? तत्र हा वदतु. एवं वा? दूरवाणी शार्ट् फिल्म्. अस्तु इदानीं मिलित्वा नृत्यं कुर्मः. एषः अपि श्रीपतिः अपि नृत्यं करोति. संस्कृतमयः वातावरणम् अस्ति. मम मित्राणि अपि सन्ति. सर्वं पश्यामः कथमस्ति इति. सम्यक् अस्ति. महोदय भवान् आगच्छतु आगच्छतु. इतरः पुरस्कारं स्वीकर्तुं तस्य अन्तः किञ्चित् भयमस्ति. किमपि नास्ति, किमपि नास्ति. यद्यपि भवतु, मम कृते एकः निश्चयः अस्ति. किमिति? अहम् एकं रूप्यकमपि पार्टि न ददामि. अतः मम भयमेव प्रार्थयामः. आगतमस्ति अत्यद्भुतं सभाभवनम्. अत्यद्भुतम् एवमस्ति. श्रीपते मध्ये उपविशामः भो. अत्र उपविशामः. भवत्याः पादरक्षा कुत्र गतवती? भवता, यतोहि अहं पुरुषः न महिला. महोदय भवतां प्रान्तं किम् अस्ति? उत्कल. ओडिशातः सन्ति. कुत्र? अत्र केरलप्रान्तीयाः सन्ति. ओ उज्जैन्. मध्यप्रदेशे. अस्माकं प्रान्तस्य नाम अस्ति मध्यभारत प्रान्त.
अस्माकं प्रान्ते बहु उत्तमाः बालकाः सन्ति संस्कृत भाषा जयतो जयतो संस्कृत भाषा लसतो वदने संस्कृत भाषा कंठे कंठे संस्कृत भाषा श्वासे श्वासे नगरे नगरे संस्कृत भाषा समस्त राष्ट्रे संस्कृत भाषा मातरम वंदे मातरम संस्कृत भाषा मानव देशे संस्कृत भाषा जम्मू देशे संस्कृत भाषा कर्नाटक देशे संस्कृत भाषा गंगा तीरे संस्कृत भाषा काशी देशे संस्कृत भाषा संस्कृत भाषा संस्कृत भाषा संस्कृत भाषा संस्कृत भाषा छात्र सम्मेलने दिनत्रयं बहु उत्तमः अनुभवः आसीत् चलरे पान्थ चल चलनीयं कर्तव्यपथे वै अविरम सततं चल अविरम सततं चल प्रेरणापि प्राप्ता संस्कृतभारत्यै धन्यवादाः